अथ चतुर्थोऽध्यायः। हरिः ॐ बिभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्दधद्यज्ञपता बविर्हूतं वातजूतो जो अभिरक्षतित्मना प्रजाः पुपोख पुरुधा विराजति उदुत्यञ्जातवेदशं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकचक्षसा भूरण्यन्तञ्जनां अनु त्वं वरुण पश्यसि देव्या वध्वर्जु आगतगुं रथेन सूर्यत्वचा मध्वा जज्ञगुं समञ्जाथे तं परक्नथायं वेनश्चितरं देवानां तं परक्नथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं बरेहि खदग्गुस्वर्भिदं प्रतीचीनं व्रजनन्दो हसे धुनिमा सुञ्जयन् तमनुया सुवर्धसे अयं वेनश्चोदयत्पृश्निगर्भा ज्योतिर्जरायुरजसो विमाने इममपाग्गुसङ्गमे सूर्यस्य सुन्नविपरा मतिभिरिहन्ति चितरं देवानामुदगादनीकन् चक्षुर्मितरस्य वरुणस्याग्नेः आपराद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्थुखश्च आन इडाभिर्विदथे सुषस्तिविश्वा नरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीखा जदद्यकच्च वृत्रहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वसे तरणिविश्वदरेशतो ज्योतिःहृदसि सूर्य विश्वमाभासिरोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मध्या कर्तोर्विततगुं सञ्जभार जदेदयुक्तः हरितः सधस्थादादरात्रिवासस्तनुते सीमस्मै तन्मितरस्य वरुणस्याभिचक्षे सूर्यो रूपं करेणुते दियो रूपस्थे अनन्तमन्यद्रुषदस्य पाजः कृष्णमन्यद्धरितः संभरन्ति वन्महां असि सूर्यबडादित्यमहां असि महस्ते सतो महिमापनस्यते धा देवमहां असि वत्सूर्यस्रवसा महां असि सतरा देवमहां असि मह्ना देवानामसूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यविश्वेदिन्दरस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन् नदीधिम अद्या देवा उदिता सूर्यस्य निरग्गुं हसः पिप्रेता निरवद्यात् तन्नो मितरो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो जातिभुवनानि पश्यन् हरिः ॐ।